श्रीलक्ष्मी श्रीमहालक्ष्मी क्षीरसागरकन्यका। उत्तिष्ठ हरिसम्प्रीते भक्तानां भाग्यदायिनी। उत्तिष्ठोत्तिष्ठ श्रीलक्ष्मि विष्णुवक्षस्थलालये। उत्तिष्ठ करुणापूर्णे लोकानां शुभदायिनी। श्रीपद्ममध्यवसिते वरपद्मनेत्रे श्रीपद्महस्तचिरपूजितपद्मपादे श्रीपद्मजातजननी शुभपद्मवक्त्रे श्रीलक्ष्मि भक्तवरदे तव सुप्रभातम्। श्रीपद्ममध्यवसिते वरपद्मनेत्रे श्रीपद्महस्तचिरपूजितपद्मपादे श्रीपद्मजातजननी शुभपद्मवक्त्रे।